ग्ला भारत, अभ्युत्थानम् अधर्मस्य, तदात्मानम् सृजाम्यहम् परित्राणाय साधूना विनाशाय च दुष्कृता संस्थापनाथाय सम्भवामि युगे युगे जय श्रीकृष्ण वसुदेवसुतन्दिवं पौष चाणु प्रमर्दनम् देवकी परमानन्दं कृष्णो वन्दे जगद्गुरुं कृष्णो वन्दे जगद्गुरुम् ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथ दशमोऽध्यायः श्रीभगवानुवाच भूयैव महाबाहो शृणु मे परमौ वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुःसुरगणा प्रभवन्न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वशः यो मामजमनादिञ्च वेति लोकमहेश्वरम् असम्मूढस्तमर्तिषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानमसम्मोह क्षमा सत्यन्दमश्रमः सुखं दुःख खम्भवो भावो भयं चाभयमेव च समता समतातुष्टिस्तपो दानं यशो यशः भवन्ति भावा भूतानां मत्त एव पृथग्विधाः महर्षयः तपूर्वे तत्त्वारो मनवस्तथा मद्भावा मानसा जाता ईर्षालोकैमा प्रजाः एतां विभूतियो मम यो वेत्ति तत्त्वतः ोभिकम्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवो मत्तसर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः मच्चित्ता मद्गत बोधयन्तः परस्परं कथयन्तश्च मा नित्यन्तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगन्तैः नमामुपयान्ति ते तेषामेवानुकम्पार्थमहमज्ञानजन्तमः नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वता अर्जुन उवाच परं ब्रह्म परन्धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यमादिदेवमजं विभुम् आहुस्त्वा मृषयः सर्वे देवर्षिर्नारदस्तथा असितो देवलोऽप्यास स्वयं चैव प्रविष्मि सर्वमेतत्रितं मन्यीयन्मा वदसी के शवा नहिते भगवन व्यक्तु विदुर देवान दानवा स्वयं मी वात्मना तमानोवे तत्त्वम् पुरुषोत्तमं भूत भावन भूतेश्वर देव देव जगत्पते

केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगौ विभूतिं च जनार्दन भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मेमृतम् श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्याह्यात्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा गुणाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च आदित्यानामहं विष्णुरुज्योतिषां रविरंसु मान् मरीचिमरुतामस्मि नक्षत्राणामहं शशी वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि भित्तेषो यक्ष रक्षसाम् वसूनां पावकश्चास्मि मे रुशिखरिणामहं पुरोधसां च मुख्यं विद्धि सेनानीनामहं स्कन्दसरसामस्मि सागरः महर्षीणां भृगुरहङ्गिरामस्मि कमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणाञ्च नारदः गन्धर्वाणां रथसिद्धानां कपिलो मुनिः उच्चैः श्रवसमश्वानां विद्धि मामृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहौवद्रन्थेनूनामस्मिकामधुक् जनश्चास्मि कन्दर्पः सर्पाणामस्मि वास्तुकिः अनन्तश्चास्मि नागाना वरुणो यादसामहम् पितॄणा मर्यमा चास्मि प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगेन्द्रोऽहं वै न ते यस्तपक्षिणाम् पवनः पवतामस्मि रामशस्त्रभृतामहं जषाणां मकरश्चास्मि स्रोतसा मस्मि जनवी सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्याविद्यानौवादप्रवदतामहम् अक्षराणामकारोऽस्मि द्वन्द्वस्सामासिकस्य च अहमेवाक्षय कालो धाता विश्वतो मुखा मृत्युर्वरश्चा उभविष्यता कीर्तिश्रीर्वाच नारीणी स्मृति धृति क्षमा साम तथा सामना गायत्री छंदम माना मगशीर्षो मृतूना कुसुम करूततामस्मी तेजस्तेजस्वी नामम जयस्म व्यवसायोस्मि सत ृषिना वा सुदेवस्मी पांडवाना धनजय मुनीप्यह व्यास कवीना मुशना कवि दंडोदमता नीतिरस्मृिगीर्षता मौनञ्चवास्मि गुह्यानां जानं यच्चापि सर्वभूतानां बीजन् तदहमर्जुन न तदस्ति विना यत्स्यान्मया नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तु देशतः प्रोक्तो विभूतेर्विस्तरो मया यद्यद्विभूतिमत्सत्त्वं श्रीमदुर्जितमेव वा तत्तदेवावगत्सत्त्वं मम तेजोशम्भवम् अथवा बहुनैतेन किवार्जुन विष्टभ्याहमिदं कृत्स्नामेकांशेन स्थितो जगत् ॐ तस्तदिति श्रीमद्भगवद्गीतासु उपनिषत्सुब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु योगेशं सच्चिदानन्दं वासुदेवौ व्रजप्रियं धर्मसंस्थापकौ वीरं कृष्णौ वन्दे जगद्गुरुं कृष्णौ वन्दे जगद्गुरुं श्री गुरु निज मनु मुकुर सुधारी जसु वरनौ रघुवर बुद्धि हीन तनु जानिके सुमिरौ पवन कुमार मोहि हरहु हरं कलेशविकार जय हनुमान ज्ञान गुण सागर जय कपि सती मुलो कौजागर रामदूत अतुलित बल धामा अंजनी पुत्र पवन नामा महावीर विक्रम बजरंगी कुमति निवार सुमति के संगी कंचन भरन विराज सुबेसा कानन कुंडल कुंचित केसा हाथ वज्र औ ध्वजा विराजे कांधे मूज जने साजे शंकर सुवन केसरी नन्दन तेजप्रताप ममा जगवन्दन विद्यावान कुनीयति चातुर राम काज करिवे को आतुर प्रभुचरित्र सुनिवे को रसिया राम लखन सूक्ष्म रूप धरि सियहि दिखावा विकटरूप रूप धरि लंक जरावा रूप धरि असुर संहारे रामचन्द्र के काज सवारे लायस जीवन लखन जियाए जी श्री रघुवीर लाए रघुपति कीनी बहुत ई तुम मम प्रिय भरत सम भाई सहस बदन तुम रोजस गावे अस कही श्रीपति कंठ लगावे सनकादिक ब्रह्मादि मुनी सानारद सा नारद सारद सहित अहिसा जम कुबेर दिख पाल ते कवि को विद सके कहाँ ते तुम उपकार सुग्री बही की नाराम मिलाय राज पद दीना तुम मंत्र विभीषण माना लंकेश्वर सब जग जाना जुग सहस्र जो जन पर मानू ही मधुर फल जानू प्रभु मुद्रिका मेली मुख जलधि जलधिलांग गए अचरज नाही दुर्गम काज जगत के जेते सुगम अनुग्रह तुम्हारे ते, ते राम दुआरे तुम रखवारे बोत न आज्ञा बिनु पैसारे सब सुख लह तुम्हारी सरना तुम रक्षक का मुकोडरना आपन तेज संहारो आपीनो लोक हाकते कांपे भूत पिशाच निकट नहीं आवे महावीर जब नाम सुनावे नासे रोग हरे सब पीरा जपत निरंतर हनुमत वीरा संकटते हनुमान छुडाव मन क्रम वचन ध्यान लावे सब पर राम तपस्वी राजा दिन के काज सकल तुम साजा और मनो जो कोई लावे सोई अमित जीवन फल पावे चारों जुग पर ताप तुम्हारा है पर जगत उजियारा साधु संत के तुम रखवारे असुर निकंदन राम दुलारे अष्ट सिद्धि नौ निधि के दाता असवर दीन जानकी माता राम रसा तुम्हारे पासा रहो रघुपति के दासा तुम्हारे भजन राम को पावे जनम जनम के दुख बिसरावे अंत काल रघुबर पुर जाई जहाँ जन्म हरि भक्त कहाई और देवता चितन धरई हनुमत से सर्व सुख करई संकट कटे मिटे सब पीरा जो सुमिरे हनुमत बल बीरा जय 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 हनुमान गुसाई कृपा गुरुदेव कि जो बा पाठ कर कोई को झूट महा सुख महासुखो जो यह पढ़े हनुमान चलिसा हो सिद्धि साखी गौरीसा तुलसीदास सदा हरिचेरा की जय नाथ हृदय महडेरा पवन तनय संकट हरना मङ्गलमूरतिरूप रामलखन सीता सहित हृदय सुर भूप सियावर रामचन्द्र की जय पवन सुत हनुमान की जय उमापति महादेव की जय